अथ 53 सर्गः। तस्य तद्वचनम् श्रुत्वा दशग्रीवो महात्मनः देशकालहितम् वाक्यम् भ्रातुरुत्तरमब्रवीत्। सम्यगुक्तम् हि भवता दूतवध्या विगर्हिता, अवश्यम् तु वधायान्यः क्रियतामस्य निग्रहः। कपीनाम् किल लाङ्गूलमिष्टम् भवति भूषणम्, तदस्य दीप्यताम् शीघ्रम् तेन दग्धेन गच्छतु। ततः पश्यन्त्वमुम् दीनमङ्गवैरूप्यकर्षितम्, सुमित्रज्ञातयः सर्वे बान्धवाः ससुहृज्जनाः। आज्ञापयद्राक्षसेन्द्रः पुरम् सर्वम् सचत्वरम्, लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयता। तस्य तद्वचनम् श्रुत्वा राक्षसाः कोपकर्कशाः, वेष्टन्ते तस्य लाङ्गूलम् जीर्णैः कार्पासिकैः पटैः। संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः, शुष्कमिन्धनमासाद्य वनेष्विव हुताशनम्। तैलेन परिशिच्याथ तेऽग्निम् तत्रोपपादयन्, लाङ्गूलेन प्रदीप्तेन राक्षसांस्तानताडयत्। रोषामर्षपरीतात्मा बालसूर्यसमाननः, स भूयः सङ्गतैः क्रूरैराक्षसैर्हरिपुङ्गवः। सहस्त्रीबालवृद्धाश्च जग्मुः प्रीतिम् निशाचराः, निबद्धः कृतवान् वीरस्तत्कालसदृशीम् मतिम्। कामम् खलु न मे शक्ता निबद्धस्यापि राक्षसाः, छित्त्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः। यदि भर्तृहितार्थाय चरन्तम् भर्तृशासनात्, निबध्नन्ते दुरात्मानो न तु मे निष्कृतिः कृता। सर्वेषामेव पर्याप्तो राक्षसानामहम् युधि, किन्तु रामस्य प्रीत्यर्थम् विषहिष्येऽहमीदृशम्। लङ्का चारयितव्या मे पुनरेव भवेदिति, रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानतः। अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये, कामम् बध्नन्तु मे भूयः पुच्छस्योद्दीपनेन च। पीडाम् कुर्वन्ति रक्षांसि न मेऽस्ति मनसः श्रमः, ततस्ते संवृताकारम् सत्त्ववन्तम् महाकपिम्। परिगृह्य ययुर्हृष्टा राक्षसाः कपिकुञ्जरम्, शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः। राक्षसाः क्रूरकर्माणश्चारयन्ति स्म ताम् पुरीम्, अन्वीयमानो रक्षोभिर्ययौ सुखमरिन्दमः। हनूमांश्चारयामास राक्षसानाम् महापुरीम्, अथा पश्यद्विमानानि विचित्राणि महाकपिः। संवृतान् भूमिभागांश्च सुविभक्तांश्च चत्वरान्, रथ्याश्च ग्रहसम्बाधाः कपिः शृङ्गाटकानि च। तथा रथ्योपरथ्याश्च तथैव च गृहान्तरान्, चत्वरेषु चतुष्केषु राजमार्गे तथैव च। घोषयन्ति कपिम् सर्वे चार इत्येव राक्षसाः, स्त्रीबालवृद्धा निर्जग्मुस्तत्र तत्र कुतूहलात्। तम् प्रदीपितलाङ्गूलम् हनूमन्तम् दिदृक्षवः, दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनूमतः। राक्षस्यस्ताविरूपाक्ष्यः शंसुर्देव्यास्तदप्रियम्, यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः। लाङ्गूलेन प्रदीप्तेन स एष परिणीयते, श्रुत्वा तद्वचनम् क्रूरमात्मापहरणोपमम्। वैदेही शोकसन्तप्ता हुताशनमुपागमत्, मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः। उपतस्थे विशालाक्षी प्रयताः व्यवाहनम्, यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितम् तपः। यदि वा त्वेकपत्नी त्वम् शीतो भव हनूमतः, यदि किञ्चिदनुक्रोशस्तस्य मय्यस्ति धीमतः। यदि वा भाग्यशेषो मे शीतो भव हनूमतः, यदि माम् वृत्तसम्पन्नाम् तत्समागमलालसाम्। स विजानाति धर्मात्मा शीतो भव हनूमतः,
यदि माम् तारयेदार्यः सुग्रीवः सत्यसङ्गरः अस्माद्दुःखाम्बुसंरोधाच्छीतो भव हनूमतः ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखो नलः जज्वालमृगशावाक्ष्याः शंसन्निव शुभम् कपेः हनूमज्जनकश्चैव पुच्छानलयुतो निलः बभौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयम् कस्मान्नमान् दहति सर्वतः दृश्यते च महाज्वालः करोति च न मेरुजम् शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदम् व्यक्तम् यद्दृष्टम् प्लवता मया रामप्रभावादाश्चर्यम् पर्वतः सरिताम् पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्थम् सम्भ्रमस्तादृक् किमग्निर्न करिष्यति सीतायाश्चानृशंस्येन तेजसा राघवस्य च पितुश्च मम सख्येन न माम् दहति पावकः भूयः स चिन्तयामास मुहूर्तम् कपिकुञ्जरः कथमस्मद्विधस्येह बन्धनम् राक्षसाधमैः प्रतिक्रियास्य युक्ता स्यात् सति मह्यम् पराक्रमे ततश्चित्वा च तान् पाशान् वेगवान् वै महाकपिः उत्पपाताथ वेगेन ननाद च महाकपिः पुरद्वारम् ततः श्रीमान् शैलशृङ्गमिवोन्नतम् विभक्तरक्षः सम्बाधमास सादानिलात्मजः स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान् ह्रस्वताम् परमाम् प्राप्तो बन्धनान्यवशातयत् विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिघम् तोरणाश्रितम् सतम् गृह्य महाबाहुः कालाय स परिष्कृतम् रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः सतान् निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्काम् प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशितादित्य इवार्चिमाली इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 53 सर्गः।